नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोहे सव्वसाहुणम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्रायाणं नमो लोहे सव्वसाहुणम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्रायाणं नमो लोहे सव्वसाहुणम् नमो अर्हन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्रायाणं नमो लोहे सव्वसाहुणम् 105 नमोकारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं परमं हवै मङ्गलम् परमं हवै मङ्गलम् परमं हवै मङ्गलम्।